प्रणामम्। भारतदेशे संस्कृतं देवभाषा इति रूपेण प्रचलन्ति। अद्यपि प्रचारं बहुरूपेण चलन्ति च। संस्कृतं देवभाषा अस्माकं पुराणः इतिहासः तदा वेद उपनिषत् सर्वाणि ग्रन्थानि देवभाषा रूपेण अस्माकं समीपे आगच्छन्ति। तद्भाषा मृतभाषा नहि जीवभाषा। अद्यपि बहुग्रन्थानि अत्र चलन्ति। अनवधि जनाः तस्य उपयोगमपि करोति। संस्कृतभाषा ग्रन्थे अनेकानि सुभाषितानि च सन्ति। ये सुभाषिताः सर्वे सुभाषिताः मैनेजमेंट तत्त्वसंहिता अस्माकं समीपे समर्पयति। अत्र एक सुभाषिता भवति, आचार्यात् पादमादत्ते पादं शिष्यस्वमेधया पादं स ब्रह्मचारिभ्यः शेषं कालक्रमेण च। ये सुभाषितस्य अर्थः वयं सर्वे ज्ञानं च विज्ञानं च। ज्ञानं तस्य अर्थः अध्यात्मज्ञानं। विज्ञानम् इति पदस्य अर्थः विशेषेण यत् ज्ञानं वर्तते तद् विज्ञानं। विज्ञानस्य आधुनिकनामः सैन्स्। शास्त्रम् इति पदस्य अर्थं सैन्स् न अस्ति, विज्ञानस्य नामः सैन्स् भवति। सो ज्ञानं तदा विज्ञानं वयं स्वीकर्तुं यदि परिश्रमं करोमः चेत् वयं सर्वरूपेण स्मरणं निर्बन्धरूपेण कुर्मः। 25% पादम् आचार्यात् पादं ज्ञानं विज्ञानमेव स्वीकर्तुं शक्यते। आचार्यः अस्माकं विद्यालये च अस्माकं पुस्तकरूपेण ग्रन्थात् च किमपि ज्ञानं विज्ञानं वयं स्वीकर्तुं परिश्रमं कुर्मः। तत् 25% पादमेव भवति। आचार्यात् पादमादत्ते पादं शिष्यस्वमेधया पादं ज्ञानं विज्ञानं स्वमेधया शिष्यः स्वयं परिश्रमं कर्तुं स्वीकरन्ति स्वीकरिष्यन्ति च। सर्वे ज्ञान विज्ञान आचार्यात् न लभति। आचार्यः केवलं 25% ज्ञानं विज्ञानमेव ददाति। अस्माकं पूर्णज्ञानं लभ्यतुं वयं स्वयं ज्ञानं विज्ञानं विद्या अविद्या च स्वीकर्तुं परिश्रमं यदि न करोति चेत् सम्पूर्णरूपेण विद्या न लभति। आचार्यात् पादं प्रथमः पादम् आचार्यात्, द्वितीयः पादं विद्यार्थी छात्रः स्वयं स्वीकरोति, तृतीयपादः स ब्रह्मचारिभ्यः। तृतीयपादं ज्ञानं विज्ञानं स ब्रह्मचारिभ्यः। अस्माकं मित्राणि सुहृत् च चर्चा वार्तालापं कर्तुम् अवसरे वयं सर्वरूपेण ज्ञानं स्वीकुर्मः। अतः ज्ञान विज्ञान स्वीकरणार्थं तृतीयपादः शृणोति
पश्यति वार्तालापं करोति चिन्तयति यः शृणोति यः पश्यति यः वार्तालापं करोति यः चिन्तयति विचारं कुर्वति सः तृतीयभागः ज्ञानं स्वीकर्तुं योग्यः भवति। शेषं कालक्रमेण च चतुर्थपादा ज्ञानं विज्ञानं कालक्रमेण अस्माकं जीविते पुरोगमनं यः करिष्यति तदवसरे बहुशास्त्राणि बहुविषयानि च अस्माकं स्वीकर्तुं योग्यता अवसरं च लभति। तत्स्वीकरणार्थम् अस्माकं मनः शुद्धरूपेण च स्थापयति तत् उपयोगं च करोति। अस्माकं मनः शुद्धरूपेण स्थापयति तदा पूर्णरूपस्य ज्ञानं स्वीकर्तुं योग्यता सिद्ध्यर्थं च यः कर्मं करोति सः सिद्धिभाक् च भवति। सो प्रत्यक्षरूपेण यत् ज्ञानं लभति तत् स्वीकरोति, परोक्षरूपेण च ज्ञानं लभति कथारूपेण अन्यस्य अनुभवरूपेण पाठरूपेण पुस्तकात् च ग्रन्थात् च सर्वे ज्ञानं विज्ञानं स्वीकर्तुं शक्यं। संस्कृतभाषा भाषायाः मातृभाषा भवति। सर्वे भाषा संस्कृतभाषात् उत्पन्नं भवति। जर्मन् भाषा अद्यापि नवीकरणं करोतुं संस्कृतभाषस्य भाषायाः उपयोगं तत्र ते सर्वे कुर्वन्ति। आङ्ग्लेयभाषा इंग्लिश भाषा अपि वयं स्मरणं करोतु चेत् संज्ञातुं शक्यम् इति पञ्च पेण्ड हेक्सा षष्ट सप्त सप्त अष्ट ओक्ट नव नोल डेक्का दश इत्यादि बहूनि भाषा पदप्रयोगं च संस्कृतात् उद्भवं संभविष्यति, संभवति च असंभवत् च। इति कारणात् वयं सर्वे संस्कृतभाषायाः प्रयोगं च करोतुं परिश्रमं करोति चेत् संस्कृतभाषा मलयाळभाषारूपेण हिन्दीभाषारूपे सामान्यरूपेण वयं संज्ञातुं शक्यं। क्लिष्टं विना प्रयासं विना संस्कृतभाषा संज्ञातुं किमपि क्लिष्टं प्रयासं नास्ति च। प्रणामम्।